ॐ गणेशाय नमः, ॐ साईनाथाय नमः, ॐ श्री श्रीदेवी भूदेवी सहित श्री वेंकटेशाय नमः, ॐ శ్రీమాత్రే నమః. ఈరోజు మీకు శ్రీ లలితా సహస్రనామములు తెలుపుతాను. అయితే ఈ పారాయణ గురించి మరియు ప్రాముఖ్యత గురించి కూడా ముందుగా తెలుసుకుందాం, తరువాత పారాయణ చేద్దాం. లలితా సహస్రనామములు అనేవి లలితాదేవిని స్తుతిస్తూ చేసే ఒక స్తోత్రము. ఈ స్తోత్రము బ్రహ్మాండ పురాణంలోని లలితోపాఖ్యానంలో ఉంది. ఈ స్తోత్రాన్ని హయగ్రీవుడు అగస్త్య మహర్షికి ఉపదేశించాడు. లలితాదేవిని సృష్టి స్థితి లయాధికారిణిగా వర్ణించారు. ఈ స్తోత్రములో వివిధ రకాలైన యోగ రహస్యాలు, మంత్రాలు, సిద్ధుల సాధనకు కావలసినవి ఉన్నాయి. లలితాదేవి భండాసురుడనే రాక్షసుడిని చంపడానికి గాను అవతరించినట్లుగా చెబుతారు. ఈ స్తోత్రంలోని పూర్వ పీఠికలో శ్రీ లలితాదేవి చరిత్రను, శ్రీపుర వర్ణనను, శ్రీ విద్యా పంచాక్షరీ మంత్రమహిమలను గురించి తెలుపబడింది. లలితా తంత్రాలలో సహస్రనామములే ముఖ్యం అని తెలుపబడింది. ఈ పారాయణ క్రమంలో ముందుగా శ్రీచక్రార్చన, పంచదశాక్షరీ జపము చేసి తరువాత సహస్రనామ పారాయణ చెయ్యాలి. ఇందుకు సాధ్యం కానప్పుడు సహస్రనామ పారాయణం చేసినా చాలని తెలుపబడింది. ఈ స్తోత్ర పారాయణం చేసిన వారిని లలితాదేవి అనుగ్రహించి వారికి సకల అభిష్టాలు నెరవేరుస్తుంది. ఈ స్తోత్ర పారాయణ త్రిమూర్తులు అనగా బ్రహ్మ, విష్ణు, మహేశ్వరులు మరియు ఇతర దేవతలు కూడా పారాయణ చేస్తారు. దీనిలో రెండవది పారాయణ భాగం. కొంతమంది పారాయణలో పూర్వపీఠిక, ఉత్తర పీఠిక కూడా చదువుతారు. మరికొంతమంది న్యాసం నుండి సహస్రనామం వరకు పారాయణ చేస్తారు. న్యాసములో పారాయణ ప్రాముఖ్యత, ప్రాశస్త్యత తెలుపుతారు. పారాయణ జపం ఎలా చెయ్యాలి, రక్షణ ఏమిటి, ఎందుకు చెయ్యాలి అనేవి ఉంటాయి. మరొకటి ఉత్తర పీఠిక. దీనిని ఫలశ్రుతి అని కూడా అంటారు. ఇందులో లలితా సహస్రనామ పారాయణ వల్ల వచ్చే ఫలితాలు తెలుపుతారు. లలితా సహస్రనామ పారాయణ వల్ల అన్ని రకాల పాపాలు తొలగిపోతాయి, సకల సంపదలు లభిస్తాయి, సర్వభోగములు లభిస్తాయి, సర్వ రోగాలను తొలగించి దీర్ఘాయుష్యును ప్రసాదిస్తుంది, కాలమృత్యువును కూడా తొలగిస్తుంది, అపమృత్యు దోషమును కూడా తొలగించును. ఇప్పుడు అందరం కూడా ఆ శ్రీమాత అమ్మవారి పారాయణ చేసి తరిద్దాం. శ్రీమాత్రే నమః. అరుణాం కరుణా తరంగితాక్షీం ధృత పాశాంకుశపుష్పబాణచాపాం అణిమాదిభి రావృతం మయూఖై అహమిచ్చేవ విభావయే భవానీం ధ్యాయేత్ పద్మాసనస్థాం వికసిత వదనాం పద్మపత్రాయతాక్షీం హేమాబాం పీతవస్త్రాం కరకలిత లసద్దేమ పద్మాం వరాంగీం సర్వాలంకారయుక్తాం సకలమభయదాం భక్తనమ్రాం భవానీం శ్రీవిద్యాం శాంతమూర్తిం సకలసురనుతాం సర్వసంపత్ప్రదాత్రీం సకుంకుమ విలేపనా మలికచుంబికస్తూరికాం సమందహసితేక్షణాం సశరచాపపాశాంకుశాం అశేషజన మోహినీం అరుణమాల్యభూషాంబరాం జపాకుసుమబాసురాం జపవిధౌ స్మరేదంబికాం. ఓం శ్రీమాత్రే నమః. శ్రీమాత శ్రీ మహారాజ్ఞి శ్రీమత్సింహాసనేశ్వరి చిదగ్నికుండ సంభూత దేవకార్య సముజ్జత ఉజ్జద్భాను సహస్రాభా చతుర్బాహు సమన్విత రాగస్వరూపపాషాఢ్య క్రోధకారోంకుశోజ్వల మనోరూపేక్షు కోదండ పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరా మజ్జద్బ్రహ్మాండ మండల చంపకాశోక పున్నాగ సౌగంధిక లసత్కచ కురువింద మణిశ్రేణీ కనత్కోటీరమండిత అష్టమీ చంద్ర విభ్రాజ దళికస్థల శోభిత ముఖచంద్ర కళంకాభా మృగనాభివిశేషక వదనస్మరమాంగళ్య గృహతోరణ చిల్లిక వక్తృలక్ష్మీ పరివాహ చలన్మీనా భలోచన నవచంపక పుష్పాభా నాసాదండ విరాజిత తారాకాంతి తిరస్కారీ నాసాభరణ భాసురా కదంబ మంజరీ క్లుప్త కర్ణపూర మనోహర తాటంక యుగలీభూత తపోనోడుపమండల పద్మరాగ శిలాదర్శ పరిభావి కపోలభూ నవ విద్రుమ బింబశ్రీణ్యకారిరదనచ్చదా. शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदा समाकर्षद्दिगन्तरा निजसल्लापमाधुर्यविनिर्वत्सितकच्छपी मन्दस्मितप्रभापूरा मज्जत्कामेश मानसा अनाकलितसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रेवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्थनी नाभ्यालवालरोमाळीलताफलकुचद्वयी लक्षरोमलताधारता समुन्नेय मध्यमा स्तनभारदळन्मज्जपट्टबन्धवळित्रया अरुणारुणकोसुम्बवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरशनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकारा जानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्गिका गूढगुल्फा कूर्मपृष्ठजयिष्णुप्रपदान्विता नकदीदिति सञ्चन्ननमज्जनतमोगुणा पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमण्डितस्त्रीपदाम्बुजा मराळिमन्दगमना महालावण्यशेवतिः सर्वारुणा अनवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिगृहन्तस्था पञ्चब्रह्मसनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घाता स्तूयमानात्मवैभवा भण्डासुरबुधोज्युक्ता शक्तिसेना समन्विता संपत्करी समारूढ सिन्दूरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढा सर्वायुधपरिष्कृता गेयचक्ररथारूढा मन्त्रिणी परिसेविता गिरिचक्ररथारूढदण्डनाथपुरस्कृता ज्वालामालिनी काक्षिप्तवह्निप्राकारमज्जगा भण्डसैन्यवधोज्युक्तशक्तिविक्रमहर्षिता नित्या पराक्रमोटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोज्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचितविषङ्गवदतोषिता विशुक्रप्राणहरणा वाराही वीर्यनन्दिता कामेश्वरमुखालोका कल्पितश्रीगणेश्वरा महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणी कराङ्गुलि नखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सबण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देवसंस्तवैभवा हरनेत्राग्नि संदग्ध काम संजीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कंठादः कडिपर्यन्त मज्जकूटस्वरूपिणी शक्तिकूटैकतापन्यकट्यदो भागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटिल्लता समरुचि षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्ति भक्तसौभाग्यदायिनी भक्तप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदा राज्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरश्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवज्या निरन्तरा निष्कारणा निष्कळङ्का निरुपाधि निरीश्वरा नीरागा रागमधनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममताहन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया मृत्युमधनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरच्चया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री समप्रदा दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रा करुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमंगला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमंत्रस्वरूपिणी सर्वयंत्रात्मिका सर्वतंत्ररूपा मनोन्मनी महेश्वरी महादेवी महालक्ष्मी मृळप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महाशक्ति महारती महाभोगा महेश्वर्या महावीर्या महाबला महाबुद्धि महासिद्धि महायोगीश्वरेश्वरी महातंत्रा महामंत्रा महायंत्रा महासना महायागाक्रमाराध्या महाभैरव पूजिता महेश्वर महाकल्पा महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी चतुष्षष्ट्यपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चंद्रविद्या चंद्रमंडलमज्झगा चारुरूपा चारुहासा चारुचंद्रा कलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मराग समप्रभा पंचप्रेतासनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञानघनरूपिणी ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविंदरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पंचकृत्यपरायणा भानुमंडलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आ ब्रह्मकीट जननी वर्णाश्रम विधायिनी निजाज्ञा रूप निगमा पुण्या पुण्य फलप्रदा श्रुतिसीमंत सिंदूरी कृतपादाब्जधूलिका सकलागम संदोह शुक्ति संपुट मौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिका नानादिनिधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नामरूप विवर्जिता ह्रींकारी ह्रीमती हृद्या हेयोपादेय वर्जिता राजा राजार्चिता राज्ञी रम्या राजीवलोचना रंजनी रमणी रस्या रणत्किंकिणी मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसग्नि रामा रमणलंपटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगतीकंदा करुणारससागरा कलावती कलारापा कांता कादंबरी प्रिया वरदा वामनयना वारुणि मदविह्वला विश्वाधिका वेदवेद्या विंध्याचल निवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञपालिनी क्षेवृद्धि विनुर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वंद्या वंदारु जनवत्सला वाग्वादिनी वामकेशी वहिनीमंडलवासिनी भक्तिमत्कल्पलतिका पशुपाश विमोचनी संहृताशेष पाषंडा सदाचार प्रवर्तिका तापत्रयाग्नि संतप्त समाह्लादन चंद्रिका तरुणी तापसाराज्या तनुमज्जा तमोपहा चिति तत्पदलक्षार्धा चिदेकरसरूपिणी स्वात्मानंदल विभूत ब्रह्माद्यानंद संततिः परा प्रत्यक्षिति रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृंगाररसंपूर्णा जया जालंधरस्थिता ओढ्याणपीठनिलया बिंदुमंडलवासिनी रहोयागाक्रमाराज्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडंगदेवतायुक्ता षाड्गुण्य परिपूरिता निच्चक्लिन्ना निरुपमा निर्वाण सुखदायिनी निच्चा षोडशिकारूपा श्रीकंठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूल प्रकृतिरव्यक्ता व्यक्ताव्यक्त स्वरूपिणी व्यापिनी विविधाकारा विद्या विद्या स्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमदी। भक्तहार्दतमोभेदभानुमद्भानुसन्ततिः शिवदूती शिवाराज्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्चक्तिश्चेतनारूपा जडश्चक्तिर्जडात्मिका गायत्री व्याहृति सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवनमदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभू चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुळ्ळा कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिधृतिः शान्ति स्वस्तिमती कान्ति नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलनिवासिनी सुमुखी नळिनी सुब्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया आरक्तावर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वस्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामाबा वदनद्वया दंशोज्ज्वला अक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्योघवृता स्निग्धोदनप्रिया महावीरेन्द्रवरदा राकिन्याम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायितोपेता डामर्यादिविरावृता रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्याम्बा स्वरूपिणी स्वादिष्टानाम्बुजगता चतुर्वक्तमनोहरा शूलाध्यायुधसम्पन्ना पीतवर्णा अतिगर्विता मेदोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दज्जन्नासक्तहृदया डाकाकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रा अस्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्याम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रानैकरसिका हाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वोदनप्रीतचित्ता याकिन्याम्बा स्वरूपिणी स्वाहा स्वधा अमति मेधा श्रुति स्मृति अनुत्तमा पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या विगतादिजगत्प्रसुः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या अचिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधि नियंत्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानारसा मत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृणालमृदुदोल्लता महानीया दयामूर्ति महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करीभूतकमलाकोटिसेविता शिरत्सिता चन्द्रनिभा पालस्ता इन्द्रधनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्ति गुणनिधि गोमाता गुहजन्मभू देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यरा कान्ता तिथिमण्डलपूजिता कलात्मिका कलानाधा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा आवरदा वागधीश्वरी ध्यानगम्या अपरिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सच्चानन्दस्वरूपिणी लोपामुद्रार्चिता लीलाक्लुप्तब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदा सद्रूपधारिणी अष्टमूर्ति अरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैकस्वरूपिणी बृहती ब्राह्मिणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावाभावविवर्जिता सुखाराज्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठनिवेशितनिजाश्रिता राज्यलक्ष्मीः कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्धधात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता साम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराज्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतंत्रा सर्वतंत्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कला आनन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्या नटेश्वरी मिथ्या जगदिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जा रम्बादिवन्दिता भवदा वस्दा वृष्टिः पापारण्यदवानला दौर्भाग्यतूला वातूला जरद्वान्तरविप्रभा भाग्याब्धिचंद्रिका भक्तचित्तकेकि घना घना रोगपर्वतदम्भोळी मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चंडिका चंडमुंडासुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गधात्री सुभगा त्र्यंबका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरादर्शा पाटलीकुस्मप्रिया महती मेरुनिलया मन्दारकुस्मप्रिया वीराराज्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराज्या मन्त्रिण्यस्तराज्यदू त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी कलानिधि काव्यकला रसज्ञा रससेवदी पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धामा परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता अमूर्ता अन्नित्यतृप्ता मुनिमानसहंसिका सच्चव्रता सच्चरूपा सर्वन्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डा आज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विवक्तस्था वीरमाता वियत्प्रसुः मुकुन्दा मुक्तिनिलया मूला विग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी जन्म मृत्यु जरा तप्त जन विश्रांतिदायिनी सर्वोपनिषदुद्गुष्टा शान्त्यतीत कलात्मिका गंभीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा अकांता कांतार्ध विग्रहा कार्याकारण निर्मुक्ता कामकेलितरंगिता कनत्कनकताटंका लीला विग्रहधारिणी। अजा क्षयविनुर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामसुधा स्मृतिः संसारपङ्कनिर्मग्नसमुद्रणपण्डिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनि निर्योनि निलया कूटस्था कुलरूपिणी वीरगोष्ठिप्रिया वीरा नैष्कर्म्या नादरूपिणी विज्ञानकलना कल्या विदग्धबैन्दवासना तत्त्वादिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्घसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्य पाटला दक्षिणा दक्षिणाराध्या धरस्मेरमुकाम्बुजा कौलिनी केवला अनर्घ्यकैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चादिशायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धूककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेसाढ्या सुवासिनी सुवासिन्यर्चन प्रीता आशोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेया स्वरूपिणी योनिमुद्रा त्रिकण्डेशी त्रिगुणा अम्बा त्रिकोणगा अनघा अद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशय ज्ञाता षडद्वातीतरूपिणी अव्याजकरुणामूर्ति अज्ञानद्वान्तदीपिका आबालगोपविदिता सर्वानुल्यङ्गशासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका एवं श्रीललितादेव्याः नाम्नां साहस्रकं जगुः। ॐ श्रीमात्रे नमः।